हरिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मैश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तम् अव्ययं कविगं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलं बत्याकोशसन्निभं तस्यान्ते सुषिरगं सूक्ष्मं तस्मिन् सर्पं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदश्यायैरश्मयस्तस्य सन्तता सन्तापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयो ऊर्ध्वाव्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वी पीताभा स्वत्यणोपमा तस्या आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात्। विष्णोर्नुकं वीत्यानि प्रवोचम्य पार्थिवानि विममेत जागुंसि यो अस्कभायदुत्तरगं सदस्तम् विचक्रमाणस्त्रेदो रुग्गायो विष्णोरराटमसि विष्णो आपृष्टमसि विष्णोऽग्नत्रेस्तो विष्णोस्योरसि विष्णो आर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्य नरो यत्र देवयवो मदन्ति रुक्रमस्य सखि बन्धुरित्था विष्णो पदे परमे मध्वपुत्सः प्रतद्विष्णुस्तवते वीत्याय मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिष्ठियन्ति भुवनानि विश्वा रोमात्रया तनुवा वृधान न ते मघित्वमन्वं च्युवन्ति उभेते विद्मर्जसे पृथिव्या विष्णो देवत्वं परमस्य वित्से चक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषे दशस्यन्
ध्रुवासो अस्य कीरयोजनासः उरुक्षितिगं सुचनिमाचकार त्रिर्देव पृथिवीमेष एताम् विचक्रमेश चर्चसम्महित्वा प्रविष्णुरस्तु तवसस्तवीयान् त्वेष गह्यस्य स्तविरस्य नाम अतो देवा अवन्तु नो यतो विष्णोर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समोढमस्य पागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोप अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदगं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रा आसो विपन्यवो जाग्रवांसः सविन्धते विष्णोर्यत्परमं पदं पर्याप्त्य अनन्तरायाय सत्त्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सत्त्वस्य जित्यै सत्त्वमेव तेनाप्नोति सत्त्वं जयति। ॐ शान्तिः शान्तिः शान्तिः।